विभ्रतः वाचस्पतिर्बलादेशां तन्वोज्य दधातु मे ॐ शतं जीवा शरदो वर्धमानः शतं हेमन्तान् शतं वसन्तान् शतमिन्द्राग्नि सविता ॐ सद्या सन्तु यजमानस्य कामाः ॐ स्वस्तिर्भवतु शुभं भवतु मङ्गलं भवतु शान्तिर्भवतु समस्तसन्मङ्गलानि भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तो भवन्तु ॐ शान्तिः शान्तिः शतमिन्द्राग्नि सविता बृहस्पतिः शतायुषा हविषेमं पुनर्दुः मनोवाञ्छाफलसिद्धिरस्तुरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ भद्रं गर्णेभिश्रुयाम देवाः भद्रं पश्येमासभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसं यदायुहायानोहव्यै ॐ त्वेषां हितः देवेभिर्मानुषेजने ॐ ये विभक्ताः वर्यन्ति विश्वारूपाणि बिभ्रतः वाचस्पतिर्बला तेषां तन्वो अद्य ददातु मे ॐ स्वस्ति न इन्द्रो वृद्धस्य वाः स्वस्ति नः भूषा विश्ववेदाः स्वस्ति नस्ताक्षो अधिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ भद्रं कर्णेभिः श्रूयामदेवाः ॐ शतं जीवा शरदो वर्धमानः शतं हेमन्तान् शतं वसन्तान् शतमिन्द्राणि सविता बृहस्पतिः शतायुषाः मङ्गलानि भवन्तु सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ता सुखिनो भवन्तु ॐ शतं जीवा शरदो वर्धमानः शतं हेमन्तान् शतं वसन्तान् शतमिन्द्राग्नि सविता बृहस्पतिः शतायुषाः ॐ स्वस्तिर्भवतु शुभं भवतु मङ्गलं भवतु शान्तिर्भवतु आयुर्भवतु आरोग्यं भवतु समस्तसन्मङ्गलानि भवन्तु కావాలంటే తీసుకోండి మీకు ॐ शतं जीव शरदो वर्धमानः शतं हेमन्तान् शतं वसन्तान् शतमिन्द्राग्नि सविता बृहत्